ओम मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र हल्सन्धिप्रकरणं पठन्तः स्मः। हल्सन्धिप्रकरणस्यास्य अस्माकं क्रमे 13 पाठाः गतपाठाः प्रवृत्ताः। अस्मिन् 13 पाठे अस्माभिः आदौ तावत् षि तुक् इति सूत्रे अर्थविचारः, नाम सूत्रस्य अर्थः यः अस्ति सः दृष्टः। तदनन्तरम् उदाहरणानि अत्र दृष्टानि। अत्र अस्माभिः 4 उदाहरणानि षष्ठोटी इति छत्वस्य विकल्पेन, झरोझरी सवर्णे इति चलोपस्य विकल्पेन, अपि च शीतुक् इत्यनेन तुगागमस्य विकल्पेन दृष्टानि। तत्र सञ्छम्भुः, सञ्चि छम्भुः, सञ्चि शम्भुः, सञ् शम्भुः इति इमानि 4 उदाहरणानि दृष्टानि। तत्र एकया कारिकया अथवा एकेन श्लोकेन एतेषां 4 रूपाणां सङ्कलनं ग्रन्थकारेण कृतं। ञछौ ञचछा ञचषा ञषा विति चतुष्टयं रूपाणामिह तुक्छत्वच्चलोपानां विकल्पनात् इति। तत्र पदान्तात् तत्र झयः परस्य एव छत्वविधिः भवति इति तत्र भाष्ये विसृपो विरप्शिन् इत्यादि वैदिकानि उदाहरणानि दत्तानि सन्ति। अन्यथा तत्रापि अपदान्तात् परस्यापि छत्वं स्यात् इति अपि काचित् स्पष्टता अत्र गतसूत्रसम्बद्धा प्राप्ता। गतसूत्रसम्बद्धा नाम षष्ठोटी इति छत्वविधियुक्ता। यद्यपि सा स्पष्टता पूर्वमपि प्राप्तैव आसीत्, परन्तु प्रत्युदाहरणम् अत्र उक्तं। किं विसृपो विरप्शिन् इत्यादि। ततः परम् अस्माभिः तत्र सूत्रम् आरब्धं ङमो ह्रस्वादचिगमो नित्यम् इति। सूत्रस्य पदच्छेदः, सूत्रस्य अर्थः च अस्माभिः दृष्टः, दृश्यमानः च वर्तते। तत्र विशेषः दृष्टः नाम अत्र ङमुट् इति आगमः भवति। तेन तत्र नाम ङम् इति प्रत्याहारः यः टित् कृतः वर्तते ङमुट् इत्यत्र, तेन प्रकृते ङम् प्रत्याहारस्थाः ये 3 वर्णाः सन्ति तैः 3 वर्णैः सह तत्र तस्य टितः सम्बन्धः भवति। अतः अत्र आगमत्रयं सिद्धं भवति। ङुट् णुट् नुट् इति 3 आगमाः क्रमशः यथासङ्ख्यनियमेन प्रवर्तन्ते इति। अयञ्च विषयः तत्र संज्ञायां कृतं यत् टित्वं तत् टित्ववशादेव ज्ञातं भवति। नाम संज्ञायां कृतं यत् टित्वं सामर्थ्यात्, नाम सामर्थ्यात् संज्ञिभिः सह सम्बध्यते। अन्यथा ङम् इति सर्वस्यापि प्रत्याहारस्य क्वचित् सकृदेव नाम तत्र आगमः न भवति खलु। ङम् प्रत्याहारस्थाः ये संज्ञिनः सन्ति, ङम् इति संज्ञा, संज्ञिनः ये सन्ति तेषाम् एव पर्यायेण क्रमशः वा तत्र आगमः भवति। अतः ङम् प्रत्याहारस्य टित्वं व्यर्थं स ज्ञापयति,
गम् प्रत्याहारस्य टित्वेन प्रयोजनं नास्ति, परन्तु गम् प्रत्याहारे ये वर्णाः सन्ति तैः सह एषः टकारः सम्बध्यते, अतः आगमत्रयम् अत्र लब्धं भवति इति। एतावदुक्त्वा तदनन्तरं नाम गतपाठस्य अन्ते व्याख्यायाः पङ्क्तिः इत्थम् अस्माभिः पठिता। ततश्च ङुट् णुट् नुट् इति त्रयः आगमाः फलिताः टित्वात् अचः आद्यवयवाः यथासङ्ख्यं प्रवर्तन्ते इति तत्र एतावान् विषयः अस्माभिः गतपाठे पठितः। अधुना वयम् इतः अग्रे पठिष्यामः। एवञ्च हल् सन्धिप्रकरणस्यास्य तत्र 14 पाठः इदानीम् आरब्धः भवति। अतः वयं गतपङ्क्तितः अग्रिमां पङ्क्तिं सरन्तः अग्रे गच्छामः। व्याख्यायाः पङ्क्तिम् अग्रिमां पङ्क्तिं गृहीत्वा अग्रे पठिष्यामः। अस्तु, किं कथयति? हेमपरे वा इति वाग्रहण अनुवृत्तिशङ्काव्युदासार्थं नित्यग्रहणम् इति। नाम गतसूत्रात् तत्र 32 इदं सूत्रं भवति। किञ्च हेमपरे वा इति 26 सूत्रं भवति तस्मिन्नेव पादे, तृतीयपादे, अष्टमाध्यायस्य तृतीये पादे। यतः इतः गतसूत्रेषु सर्वत्रापि तस्मात् सूत्रात् वा इत्यस्य ग्रहणम् अस्माभिः दृष्टं, नाम अनुवर्तनं दृष्टं। सम्यक् शीतुक् इत्यत्रापि विकल्पेन एव कार्यं कृतम्। अतः तत्र गतेषु 2 सूत्रेषु हेमपरे वा इत्यतः वा इत्यस्य पदस्य यदनुवर्तनं प्राप्यमाणं वर्तते तत् अत्र न भवतु, एतदर्थं प्रकृते नित्यग्रहणं कृतम् इति। तत्र व्याख्यात्रा एकः विशिष्टः प्रयोगः कृतः अस्ति अस्यां पङ्क्तौ। सः प्रयोगः भवद्भिः दृष्टः स्यात्। व्युदासः व्युदासो अर्थात् परित्यागः इति अर्थः भवति। पश्यन्तु, वाग्रहण अनुवृत्तिशङ्का व्युदासार्थम् अथवा परिहारार्थम् अथवा निवृत्त्यर्थं तादृश्याः शङ्कायाः निवृत्तिः भवतु, अथवा वाग्रहणं यद्भवति तस्य वाग्रहणस्य परित्यागः भवतु, एतदर्थं सूत्रे तत्र नित्यम् इति पदस्य ग्रहणं कृतम् इत्यर्थः। समीचीनं। तर्हि इदानीं क्रमशः अस्माभिः उदाहरणानि द्रक्ष्यन्ते। आदौ ङुटः उदाहरणं, नाम गुडागमस्य उदाहरणं, तदनन्तरं णुडागमस्य उदाहरणं, तदनन्तरं नुडागमस्य उदाहरणं क्रमशः द्रक्ष्यामः। तत्र ङुडागमस्य प्रथमम् उदाहरणं मूले दत्तं, तत्प्रस्तौति व्याख्याता प्रत्यङ्गात्मेति। तत्र प्रत्यङ् आत्मा इति तत्र विग्रहः क्रियते। तदेव च एषः कथयन् अस्ति। तत्र प्रत्यङ्, वस्तुतः प्रत्यङ् इत्यस्य शब्दस्य पश्चिम इति अर्थोऽपि भवति, अथवा प्रतिगतः इत्यपि अर्थः भवति। बहवः अर्थाः भवन्ति। पश्चिमदिक् इत्यपि अर्थः भवति। तत्र प्रसङ्गानुरोधेन अपेक्षितः अर्थः स्वीकर्तुं शक्यते। अस्माकं तु सद्यः अत्र कार्यं वर्तते, सन्धिप्रयोगः साधनीयः इति। अस्तु, तर्हि कथयति प्रत्यङ् आत्मा इति स्थिते आकारात् प्राक् ङुट् एवं खलु? नाम तत्र पश्यन्तु, सूत्रस्य याः याः अपेक्षाः सन्ति ताः द्रष्टव्याः। अर्थः कथं दृष्टः? ह्रस्वात् परः यः ङम्
प्रत्यङ् इत्यत्र वयं पश्यन्तः स्मः ह्रस्वात् परतः ङम् अस्ति। ह्रस्वः कः? यकारात् परतः विद्यमानः अकारः। तस्मात् परतः ङम् प्रत्याहारस्य वर्णः वर्तते ङकारः। तस्मात् परतः स्वरः अर्थात् अच् अस्ति। कः? आत्मा इत्यस्य आ। अतः तत्र कथयति आकारात् प्राग् ङुट् ङुटः ङ अवशिष्यते। कुतः आकारात् प्राग् इति कुतः उक्तम् इति चेत् आद्यन्तौ टकितौ इति परिभाषाद्वारा इदं लब्धं भवति। नाम आद्यन्तौ टकितौ इति परिभाषया आकारस्य आद्यवयवत्वेन आगत्य एषः ङुट् तिष्ठति इत्यर्थः। अतः तत्र प्रत्यङ् ङ आत्मा एवं स्थितिः जायते। एवं किल? प्रत्यङ् ङ आत्मा। तर्हि मेलनेन यदि लिखामः अत्र ङकारद्वयं श्रूयते। एकस्तु प्रत्यङ् शब्दस्य अन्त्यः वर्णः, अपरः ङुडागमद्वारा लब्धः यः ङ-वर्णः सः। अतः प्रत्यङ्गात्मा इति रूपं तत्र साध्यते। समीचीनम्। ततः तत्र णुटः इदानीम् उदाहरणम् अस्ति अग्रे। सुगण ईशः इति तत्र कथयति। सुगण इति शब्दस्य रूपसिद्धिविषये कथयति किञ्चित्। गणसङ्ख्याने चुरादिः नाम चौरादिकः धातुः वर्तते गण इति। तत्र उच्यते ण्यन्ताद् विचि णिलोपः। नाम चुरादिः अयं धातुः, अतः णिच् प्रत्ययः भवति गण णिच्। गण इ नाम गण इत्यत्र यः अकारः सः गच्छति गण इ गणि। ततः अग्रे उच्यते ण्यन्ताद् विचि लोपः। नाम ण्यन्तात् विच् प्रत्ययः भवति, तस्य विच् प्रत्ययस्य लोपः भवति। ततः णेः अपि लोपः भवति। सु इति उपसर्गः भवति। अतः सुगण अथवा समासः पश्चात् कर्तव्यः। अत्र प्रादिसमासः कर्तव्यः। शोभनश्चासौ गण च। गण अर्थात् गणयति इति गणः इति वा तत्र व्युत्पत्तिः दर्शनीया। सम्यक्। नाम विच् प्रत्ययः एव अत्र कृत् प्रत्ययः भवति। अग्रे कथयति न तु क्विप्। क्विप् प्रत्ययः तु अत्र न भवति। कुतः कथयति? अनुनासिकस्य कुज्झलोः ङिति इति दीर्घप्रसङ्गात्। नाम क्विपि सति अत्र दीर्घः स्यात्। गाण इति स्यात्, गाण इति न गण इति अस्ति। तर्हि का स्थितिः? सुगण ईशः इति खलु स्थितिः अस्ति। परन्तु ततः पूर्वं किमपि अन्यदपि कथयति। ङमुटि कर्तव्ये णिलोपस्तु न स्थानिवत्। अत्र अस्माभिः णेर्लोपः अपि क्रियते। णेर्णिटि सा सर्वापि व्यवस्था अग्रे द्रक्ष्यते। वस्तुतः सुगण इत्यस्य या अत्र रूपसिद्धिः उच्यमाना वर्तते सा सर्वापि रूपसिद्धिः अग्रे अस्माभिः ज्ञास्यते। एतदर्थं चुरादिगणस्थः गणधातुविषयः पठनीयः भविष्यति। तत्र णिच् प्रत्ययविधानं पठनीयं भविष्यति। कृदन्तेषु विच् प्रत्ययस्य ज्ञानम् अस्माकं भवेत्। क्विप् प्रत्ययः कस्मिन् अर्थे कथं भवति, पुनः अनुनासिकस्य कुज्झलोः ङिति इत्यादिसूत्राणाम् अपि ज्ञानम् अपेक्षितं। सम्यक्। तथापि सामान्येन कथयन् अस्ति। अतः अस्माभिः श्रोतव्यं। मुख्यं कार्यं तु सुगण ईश इत्यत्र एव सद्यः अस्माकं वर्तते। अग्रे कथयति ङमुटि कर्तव्ये णिलोपस्तु न स्थानिवत्। नाम ङमुट् अर्थात् अत्र णुट् ङमुट् अर्थात् कः ङमुट् भविष्यति? णुट् इत्याख्यः ङमुट् भविष्यति। तस्मिन् कर्तव्ये णिलोपः तु न स्थानिवत्। नाम णिलोपः स्थानिवत् यदि जातः, गण इत्यस्मात् णिच् खलु कृतः, तर्हि
णकारः यः अस्ति ङम् प्रत्याहारस्थः तस्मात् परतः अच् न लप्स्यते। ईश् इत्यस्य ईकारः न लप्स्यते। कुतः? लोपस्य स्थानिवद्भावात्। कस्य लोपस्य? णिचः लोपस्य। तर्हि मध्ये णिचः श्रवणं स्यात्। णिच च ईरूपेण तत्र दृश्यते, अतः ईरूपेण तत्र तस्य णिचः श्रवणं स्यात्। अतः परन्तु तत् स्थानिवत्वेन अत्र न लभ्यते। कुतः इति चेत् पूर्वत्रासिद्धेन स्थानिवत् नाम पूर्वत्रासिद्धकाण्डे स्थानिवत्वं न भवति, आदेशः स्थानिवत् न भवति इति वक्ष्यते। अग्रेपि वक्ष्यते, पूर्वमपि अस्माभिः क्वचित् कस्मिंश्चित् विचारे इदं वचनं पठितम् अस्ति। अतः पूर्वत्रासिद्धे स्थानिवद्भावो न भवति। अतः प्रकृते नमो ह्रस्वादचिगमनन्त्यम् इति गमुटविधिः तदेव पूर्वत्र सिद्धकाण्डे अर्थात् असिद्धकाण्डे एव खलु वर्तते। असिद्धकाण्डं नाम त्रिपादी। अतः तत्र स्थानिवद्भावो न भवति इति उच्यते। कुतः न उच्यते तस्य विशिष्य तत्र प्रयोजनानि तु अस्माभिः अग्रे प्रकरणेषु एव पठिष्यन्ते। सम्यक्। अस्तु, तर्हि एतावता सुगण इति शब्दः साधितः। कथयति सुगण ईश इति स्थिते ईकारात् प्राक् ङुट् क्षन्तव्यः णुट् इति। तर्हि अत्रापि तत् सर्वमस्ति। ङम् प्रत्याहारस्थः वर्णः णकारः ह्रस्वात् परतः अस्ति। सः ह्रस्वः गकारात् परतः अस्ति अकारः। तस्मात् ङम् प्रत्याहारात् च परतः अच् अस्ति। ईश इत्यस्य ई इति तस्य णुडागमः भवति। अतः सुगण ण ईश मेलनेन सुगणीश सुप्रत्ययः सस्य ऋत्वे विसर्गे सति सुगणीशः इति रूपं सिद्ध्यति। इति संहिताविवक्षायां यदा तु संहिता नास्ति तदा सन्धिकार्यमपि न भवति, तदा पृथकपि लेखितुं शक्नुमः। सुगण ईशः। एवमेव गत उदाहरणे अपि संहितायाः अविवक्षायां सन्धिकार्यस्यापि अभावः, अतः तत्र प्रत्यङ् आत्मा इति पृथकपि लेखितुं शक्नुमः। सन्धिविवक्षायां तु प्रत्यङ्गात्मा इति अस्माभिः लेखनीयम्। सम्यक्। ततः अग्रे सन्नच्युतः इति तृतीयः प्रयोगः। सन् शब्दः तदेव अस् धातोः शत्रन्तोऽपि भवति। सन् इति सज्जनस्य कृते अपि प्रयुज्यते कश्चन शब्दः। तत्र उच्यते सन् अच्युत इति स्थिते अकारात् प्राक् नुट्। सन् इत्यत्र अच्युत इत्यस्य यः अ इति वर्णः वर्तते तस्मात् पूर्वं नुडागमः भवति। अतः सन् न अच्युत। अपि च यद्यदपेक्षितं तत् सर्वमत्र अस्ति। ङम् प्रत्याहारस्थः वर्णः नकारः ह्रस्वात् परतः अस्ति। स च ह्रस्वः सकारात् परतः अस्ति अ इति। ततः सन् अच्युत इत्यत्र तस्मात् ङम् प्रत्याहारस्थात् अर्थात् नकारात् परतः अच् अपि अस्ति। अतः तस्य अचः अत्र नुडागमः भवति। अतः सन् न अच्युत मेलनेन सन्नच्युत इति रूपं सिद्धं भवति। सम्यक्। यदि तु सन्धिः न क्रियते वाक्यादिषु तदा तु तत्र सन् अच्युत इति नुडागमरहितं रूपम् अपि वयं प्रयोक्तुं शक्नुमः एव। समीचीनम्। इति अत्र कश्चन विशेषः। इदानीम् अत्र अग्रे प्रसङ्गवशात् केचन इतोपि विचाराः उच्यमानाः वर्तन्ते, ये तावत् सद्यः मूले तु नोक्ताः परन्तु मूलसम्बद्धाः एव सन्ति। तेषां विचाराणामपि श्रवणं कर्तव्यं। यतः
अग्रिमप्रकरणेषु निश्चयेन क्वचित् लाभाय भविष्यन्ति एते श्रुताः विचाराः। अस्तु, किं कथयति तत्र न च परमदण्डिनौ इत्यत्र परमदण्डिन औ इति स्थिते प्रत्ययलक्षणेन अन्तर्वर्तिविभक्त्या पदत्वात् नुट् स्यात् इति वाच्यम् इति। सम्यक् तत्र पश्यन्तु, परमश्चासौ दण्डी च कर्मधारयः वर्तते। विशेषणं विशेष्येण बहुलम् अनेन समासः, अथवा सन्महतपरमोत्तमोत्कृष्टाः पूज्यमानैः इत्यनेन वा समासः। तत्समासविधानं वयम् अग्रे द्रक्ष्यामः। नाम अस्याः पङ्क्तेः अवगमनाय आदौ परमदण्डिनौ इति रूपस्य तत्र सिद्धिः सम्यक्तया ज्ञातव्या। आम्, तत्र द्विवचनत्वेन विग्रहः कर्तव्यः। परमौ च एतौ दण्डिनौ। दण्डीकः दण्डः अस्य अस्ति इति दण्डी, अथवा दण्डः अस्मिन् अस्ति इति दण्डी। संन्यस्ताः परिव्राजकाः भवन्ति खलु, ते हस्ते दण्डं गृह्णन्ति। शङ्कराचार्यपरम्परायां वा अथवा जैनिनां बौद्धानां वा परम्परायां, वैदिकानां सन्यासिनां वा परम्परायां तत्र सन्न्यस्ताः दण्डं गृह्णन्ति, अथवा वटवः ब्रह्मचारिणः गुरुकुलीयाः ये भवन्ति तेपि दण्डं गृह्णन्ति, अतः ते दण्डिनः इत्युच्यन्ते। अस्तु, भवतु। तर्हि कथं विग्रहः आदौ? परमौ च एतौ दण्डिनौ, एवं रीत्या विग्रहः क्रियते। तस्य अलौकिकविग्रहः परम औ दण्डिन औ। सन्महतपरमोत्तमोत्कृष्टाः पूज्यमानैः इत्यनेन वा विशेषणं विशेषेण बहुलम् इत्यनेन वा सूत्रेण समासः भवति। तदनन्तरं कृत्तद्धितसमासाश्च इत्यनेन प्रातिपदिकसंज्ञा भवति। तदनन्तरं सुपोधातुप्रातिपदिकयोः इत्यनेन सुब् लुक् भवति। नाम विभक्त्योः लुक् भवति। विभक्ति अत्र के वर्तेते इति चेत् औ। परम औ दण्डिन औ, एवं खलु। अत्र विभक्ति वर्तेते। सम्यक्। अतः प्रकृते किम् अवशिष्यते? परमदण्डिन् इति अवशिष्यते। तस्य द्विवचने कथनं यदि कर्तव्यं तर्हि परमदण्डिनौ। परमदण्डिन् इति शब्दात् औ इति प्रत्ययः आगच्छति। परमदण्डिनौ इति रूपं सिद्ध्यति। एकवचने अपि साधयितुं शक्नुमः, परन्तु तत्र रूपं परमदण्डी इति भविष्यति। सम्यक्। अथवा तदेव परमश्चासौ दण्डी च इति एतादृशः विग्रहः सर्वोऽपि कर्तव्यः भविष्यति। तर्हि तस्य एकवचने परमदण्डी इति रूपं भविष्यति इत्यर्थः। तर्हि तत्र अस्य रूपाणि एवं परमदण्डी, परमदण्डिनौ, परमदण्डिनः, परमदण्डिनं, परमदण्डिनौ, परमदण्डिनः, एवं रीत्या। तर्हि पश्यन्तु, अत्र अस्माभिः समासः कृतः। समासानन्तरं समस्तपदम् एकं निर्मितं। समस्तपदानन्तरं द्विवचने परमदण्डिनौ इति रूपं साधितं। तर्हि पश्यन्तु, परमदण्डिन औ इत्यवस्थायाम् एषा समासात् अग्रिमा स्थितिः अस्ति। समासस्य यद् लौकिकविग्रहः अलौकिकविग्रहः च अस्माभिः दृष्टः, तस्मात् अग्रिमा स्थितिः एषा वर्तते। नाम अन्तिमं निष्पन्नं पदम् अत्र
अत्र औ प्रत्ययस्य योजनेन परमदण्डिनौ इति सिद्धं भवति। समीचीनं। तर्हि अत्र परमदण्डिन् इत्यत्र समासवेलायां या विभक्तिः लुप्ता अर्थात् यस्याः अस्माभिः तत्र स्मरन्तु परम औ दण्डिन औ इत्यवस्थायाम् औ इति विभक्त्योः लुक् खलु कृतः केन? सुपोधातुप्रातिपदिकयोः, अर्थात् लोपः कृतः। समीचीनं। लोपः कृतः तर्हि अत्र प्रत्ययलोपे प्रत्ययलक्षणम् इति एकं सूत्रं यदग्रे पठिष्यते तत् सूत्रं भवतां पूर्वमपि चर्चितम्, अस्माभिः पूर्वमपि चर्चितम् अस्ति, भवतां परिचितं तत् सूत्रम् अस्ति। यद्यपि अत्र ग्रन्थे सद्यः न तत् पठितम्, अग्रे पठिष्यते। तेन दण्डिन इत्यत्र यः औ लुप्तः पूर्वं विग्रहानन्तरं समासानन्तरं च सः प्रत्ययलक्षणत्वेन समाश्रीयते। प्रत्ययः लुप्तः भवति परन्तु तस्य तत्र स्थितिः तु भवत्येव, प्रत्ययलक्षणत्वेन तदाश्रितं कार्यं तु भवत्येव। सम्यक्। तर्हि परमदण्डिन औ इत्यवस्थायां कथयति अग्रे पश्यन्तु। प्रत्ययलक्षणेन नाम लुप्तः यः प्रत्ययः नाम विग्रहवेलायां यः प्रत्ययः लुप्तः आसीत् सः अत्र प्रत्ययलक्षणत्वेन उपस्थितः एव भवति। आम्, या स्थितिः अस्माभिः स्वीकृता वर्तते परमदण्डिन औ, तत्र औ भिन्नः, एषः औ भिन्नः। एषः तु निष्पन्नात् समस्तपदात् विहितः औ अस्ति द्विवचने। विग्रहवेलायां तु तत्र यौ प्रत्ययौ अस्माभिः विहितौ परमौ च एतौ दण्डिनौ कर्मधारयार्थं, तत्र विद्यमानः औ भिन्नः। अतः तत्र विद्यमानः यः औ तस्य विषये अत्र उच्यमानम् अस्ति। अर्थात् प्रकृते सः औ परमदण्डिन् इत्यस्मात्, तत् दण्डिन् इत्यस्मात् यः औ अस्माभिः लोपितः, यस्य लोपः कृतः, सः प्रत्ययलक्षणत्वेन अत्र आश्रीयते। अतः तत्र उच्यते प्रत्ययलक्षणेन अन्तर्वर्तिविभक्त्या, तदेव अन्तर्वर्तिविभक्त्या नाम या विभक्तिः तत्र लुप्ता सा नाम अन्तः वर्तते या विभक्तिः, सा विभक्तिः अन्तर्वर्तिविभक्तिः नाम लोपं प्राप्य या न दृश्यमाना वर्तते। उच्यते पदत्वान्नुट् स्यादिति वाच्यं, नाम तत्र परमदण्डिन औ औ, प्रथमः यः मया औ उक्तः सः औ तत्र साक्षात् न दृश्यते, प्रत्ययलक्षणत्वेन आश्रीयते। अतः अस्य परमदण्डिन इत्यस्य अपि पदत्वम् अस्ति। समीचीनं। नाम अत्र परमदण्डिनौ इति एतस्य एव पदत्वम् अस्ति इति न, प्रत्ययलक्षणत्वं समाश्रित्य परमदण्डिन औ इत्यवस्थायां परमदण्डिन इति एतावतः भागस्य यत् प्रातिपदिकत्वेन दृश्यमानं वर्तते, समासनिष्पन्नप्रातिपदिकत्वेन यद् दृश्यमानं वर्तते तस्यापि पदत्वम् अस्ति। तर्हि तत्र पूर्वपक्षी कथयति परमदण्डिन् औ इत्यवस्थायां परमदण्डिन् इत्यस्य पदत्वम् अस्ति खलु, अतः कुतः प्रत्ययलक्षणत्वेन विभक्तेः आश्रयणेन, सुपः आश्रयणेन अस्यापि सुबन्तत्वात् पदत्वम् अस्ति खलु, अतः ङमो ह्रस्वादचिगमणुनित्यम् इत्यनेन अत्र ह्रस्वात् इकारात् परतः यः अस्ति ङम् नकारः, तस्मात् नकारात् परतः यः अस्ति औ, अर्थात् समस्तपदात् विहितः यः औ, तस्य नुडागमः स्यात्।
तर्हि अत्र परमदण्डिन न औ इति मेलनेन परमदण्डिनौ इति रूपं स्यात्। परन्तु तत्तु अनिष्टं, नापेक्षितम्। अतः प्रयोगः तु परमदण्डिनौ इत्येव अपेक्षितः। अत्र नुटः तु प्रवृत्तिः अस्माभिः न कर्तुं शक्यते। परमदण्डिनौ इति अनिष्टः प्रयोगः भविष्यति। अतः तस्य कृते उच्यते। इदानीं पङ्क्तेः आरम्भं पश्यन्तु, कथम् आरम्भः कृतः। न च, अर्थात् एवं न शङ्कनीयम्, एवं न वाच्यं। किं न वाच्यं तदस्माभिः विस्तरेण श्रुतमेव। नाम एवं न वाच्यम् इति। कुतः तर्हि पूर्वपक्षी पृच्छति, कुतः एवं न वाच्यं? पाणिनेः विहितानां नियमानाम् एव मया प्रदर्शनं कृत्वा अथवा अत्र उपस्थापनं कृत्वा अत्र नुडागमः भवतु इति खलु उक्तम्। अतः तस्य नियमानां तदेव प्रत्ययलोपे प्रत्ययलक्षणम् इत्यादि, अपि च नुडागम नियमाः सर्वेपि अथवा ये विधयः अत्र प्राप्यमाणाः वर्तन्ते ते कथं वार्यन्ते भवता, तत्र युक्तिः दर्श्यते। किम् उत्तरपदत्वे च पदादिविधौ इति प्रत्ययलक्षणप्रतिषेधात्। यद्भोः अग्रे एकः नियमः आगमिष्यति। एकं वार्तिकं वयं पठिष्यामः। वार्तिकं वा परिभाषा वा काचित् अस्ति। किम् उत्तरपदत्वे च अपदादिविधौ इति। तत्र उत्तरपदत्वे सति अपदादिविधौ नाम उत्तरपदे नाम उत्तरपदत्वे नाम उत्तरपदं यद् वर्तते तत्र अपदादिविधौ नाम न पदादिविधौ, नाम पदम् अस्ति, पदस्य आदिः पदादिः, पदादिसम्बद्धः विधिः पदादिविधिः। अथ पदादिविधिः यदा उत्तरपदत्वे सति अथवा उत्तरपदे पदादिविधिः यदा न कर्तव्यः भवति तदा प्रत्ययलक्षणं न भवति, तस्य प्रत्ययलक्षणस्य प्रतिषेधः भवति इति अग्रे पठिष्यते अस्माभिः। अत्र सैव स्थितिः अस्ति। परम् इति पूर्वपदम् अस्ति, उत्तरपदम् इति दण्डिन इति अस्ति। अतः परमदण्डिन इत्यत्र तत्र उत्तरपदं यद् वर्तते दण्डिन, तत्र अस्माभिः आदिविधिः नाम उत्तरपदस्य पदादिविधिः तु न क्रियमाणः वर्तते, तत्र तु अन्त्यविधिः अस्ति। नाम अन्ते गत्वा तत्र अन्त्यात् परस्यापि तत्र नुटागमः तत्र क्रियमाणः वर्तते। अतः यदा अपदादिविधिः अर्थात् पदादिविधिः उत्तरपदस्य न कर्तव्यः भवति तदा तत्र प्रत्ययलक्षणं न भवति, प्रत्ययलक्षणस्य प्रतिषेधः भवति। आम्, यदि तु उत्तरपदस्य पदादिविधिः कर्तव्यः भवति तदा तु प्रत्ययलक्षणं भविष्यत्येव, पदादिविधौ कर्तव्ये। अपदादिविधौ कर्तव्ये तु प्रत्ययलक्षणस्य प्रतिषेधः तत्र भवत्येव। अतः प्रकृते प्रत्ययलक्षणत्वेन औ इति आश्रयितुं न शक्यते। क्व परमदण्डिन इत्यत्र सा तर्हि अन्तर्वर्तिनी विभक्तिः सा अत्र यदा आश्रयितुमेव न शक्यते तर्हि परमदण्डिन्यस्य पदत्वमपि न भवति। परमदण्डिन्यस्य पदत्वाभावे इदानीं पदस्य अन्ते ङम् न लभ्यते। पदस्य अन्ते यदि ङम् न लभ्यते तर्हि ततः परतः विद्यमानस्य अचः ङमुडागमोऽपि न भवति इत्युच्यते। इति परिहारः उच्यते। यद्यपि अत्र उत्तरपदे चापदादिविधौ इति नियमः एषः अस्माभिः शब्दाधिकारप्रकरणे पठिष्यते, तथापि अत्र चिन्तनम् एकं कृतं वर्तते। अपि च एकं परिष्कारं वदामि। मम पुस्तके तत्र परमपण्डिन् इति जातम् अस्ति। परमदण्डिन् अत्र पाठः किञ्चित् सम्यक् कर्तव्यः। द प स्थाने द इति कर्तव्यः।
सम्यक् परमदण्डिन् इति जायते। सम्यक् इति कश्चन एतद् विषये विशेषः उक्तः। नाम भ्रान्तिनिवारणं कृतं पूर्वपक्षिणः, स्पष्टता अपि काचित् कृता। ततः अग्रे कथयति, वस्तुतस्तु उत्तरपदत्वे च इति प्रत्ययलक्षणप्रतिषेधः यत्र उत्तरपदस्य कार्यत्वं तत्रैव प्रवर्तते। नाम उत्तरपदत्वे चापदादिविधौ एवं खलु इति यः लक्षणप्रतिषेधः यः उक्तः वर्तते सः कुत्र प्रवर्तते, क्व प्रवर्तते इति चेत् यत्र उत्तरपदस्य कार्यत्वं, कार्यम् अस्य अस्ति इति कार्ये, कारिणः बहवः कार्यत्वं, नाम उत्तरपदे विद्यमानवर्णानां स्थाने अथवा विद्यमानवर्णेषु एव अथवा उत्तरपदे एव किमपि कार्यं जायमानं स्यात् इति तत्रैव प्रवर्तते, नाम तत्रैव तस्य प्रवृत्तिः भवति। अतः प्रकृते तत्र वयं यद् उदाहरणम् अधुना स्वीकृतवन्तः, किं परमदण्डिन औ, तत्र उत्तरपदं यद् वर्तते दण्डिन्, तत् कार्ये नास्ति। अत्र पुनः इदानीं पूर्वपक्षी उत्थितः वर्तते। तत् कार्ये नास्ति, नाम कार्यम् अस्य अस्ति इति कार्ये। दण्डिन् इत्यत्र अस्माभिः किं कार्यं क्रियते भोः? किमपि न क्रियते। किं दण्डिन् इत्यस्य विद्यमानस्य नकारस्य द्वित्वं क्रियते वा? न। तस्य अनुस्वारः वा कश्चन आगमः वा तस्य क्रियते वा? न। तस्य तु एकः वर्णः निमित्ततया आश्रीयते तावदेव, नकारः, ङम् प्रत्याहारस्थः वर्णः। ततः परतः विद्यमानस्य एव खलु गमुडागमः भवति। अतः एषः सिद्धान्तः अग्रे वक्ष्यते, किं नाम प्रत्ययलक्षणप्रतिषेधः, नाम उत्तरपदत्वे चापदाद्विधौ इति प्रत्ययलक्षणप्रतिषेधः यत्र उत्तरपदस्य कार्यत्वं तत्रैव प्रवर्तते। तर्हि अत्र तु उत्तरपदस्य कार्यत्वं तु नास्ति, नाम दण्डिन् इत्यत्र तु किमपि कार्यं वयं न पश्यामः तस्य। तत्र नकारस्य द्वित्वं वा तस्य अनुनासिको वा अथवा अन्यविधं किमपि कार्यं तादृशं तु किमपि न पश्यामः। ngमुट् कर्तव्यः, सः तु अग्रे विद्यमानस्य स्वरस्य एव भवति, मानव। तर्हि प्रकृते प्रत्ययलक्षणप्रतिषेधः एव न प्रवर्तते भोः। अतः प्रत्ययलक्षणप्रतिषेधः एव न यदि प्रवृत्तः तर्हि ngमुडागमः भवतु इति पूर्वपक्षः पुनः उत्थितः। सः कथयन्नपि अस्ति, नाम अत्र मानं किम् अस्ति, नाम प्रत्ययलक्षणप्रतिषेधे यत्र उत्तरपदस्य कार्यत्वं तत्रैव प्रत्ययलक्षणप्रतिषेधः तत्रैव प्रवर्तते यत्र उत्तरपदस्य कार्यत्वं भवति। तत्र मानं दर्शयति, नाम किं तत्र विनिगमकं कथयति। अन्यथा पदव्यवायेऽपि इति निषेधः माशकुम्भवापेन इत्यत्र न स्यात् इति। पदव्यवायेऽपि इत्यनेन किमुच्यते? नाम पदेन व्यवायः नाम व्यवधानं यत्र कृतं वर्तते, यत्र कृतं भवति तत्र नकारस्य णत्वं न भवति। नाम पूर्वस्मिन् पदे निमित्तं भवति ऋ इति किञ्चन निमित्तं यदि भवति तर्हि तत्र परतः यदि किमपि तत्र नैमित्तिकं नाम नकारः भवति, तर्हि नकारः यत्र भवति तत्र निमित्तनैमित्तिकयोः मध्ये यदि किञ्चन पदं भवति, पदेन व्यवधानं कृतं भवति। यथा अत्र पश्यन्तु, माष इत्यत्र निमित्तं वर्तते षकारः, वापेन इत्यत्र
तत्र नाम नैमित्तिकं वर्तते नकारः तृतीयाविभक्तेः एकवचने, तत्र णत्वं प्राप्तं भवति। परन्तु तस्य णत्वस्य निषेधः तत्र पदव्यवायेपि इत्यनेन क्रियते। कुतः? यतः मध्ये माशवापेन इत्यनयोः द्वयोः पदयोः मध्ये कुम्भ इति पदेन व्यवधानं कृतं वर्तते। सम्यक्। नाम तदेव इदानीं यदि तत्र प्रत्ययलक्षणप्रतिषेधः यः उच्यमानः वर्तते, सः यदि तादृशे स्थले प्रवर्तेत यत्र नाम उत्तरपदस्य कार्यत्वं नास्ति, तर्हि पदव्यवायेपि इति निषेधः माशकुम्भवापेन इत्यत्र न प्रवर्तेत। नाम प्रत्ययलक्षणस्य प्रत्ययलक्षणप्रतिषेधः यः वर्तते सः तत्रैव प्रवर्तते यत्र उत्तरपदस्य किमपि कार्यत्वं भवति इति। तर्हि प्रकृतपदव्यवायेपि इत्यनेन कः सम्बन्धः अस्य विचारस्य इति चेत्, नाम तत्र माशकुम्भवापेन इत्यत्र पश्यन्तु, माशापेक्षया अग्रे पदं वर्तते कुम्भपदं, तस्य तु किमपि कार्यत्वं नास्ति, तस्य किमपि कार्यं नास्ति, तस्य कार्यत्वं नास्ति, अतः प्रत्ययलक्षणप्रतिषेधः अपि तत्र न प्रवर्तते। नाम प्रत्ययलक्षणत्वं तत्र भवत्येव। प्रत्ययलक्षणत्वं यदि भवति तर्हि तत्र कुम्भ इति मध्ये विद्यमानस्य शब्दस्य पदत्वं भवति। पदत्वं यदि भवति तर्हि पदेन अत्र व्यवायः नाम व्यवधानं भवति। व्यवधानं भवति चेत् प्राप्तं णत्वं निषिद्धं भवति इति तत्र एषः विषयः कश्चन अत्र विशिष्टः उच्यते। यद्यपि अयमपि प्रौढः एव विचारः, अग्रे च एतदर्थं पश्यन्तु, एतत् सर्वं पदव्यवायेपि इति णत्वप्रकरणं पठनीयं भविष्यति, तत्र पदव्यवायेपि इति निषेधोऽपि पठनीयः भविष्यति। अतः तदेतत् सर्वेपि विचाराः अग्रिमेषु प्रकरणेषु स्फुटतां यास्यन्ति। कथयति तर्हि पूर्वपक्षी एतावता सम्यक् सिद्धान्तान् प्रतिपादितवान् अस्ति स्वकीयान्। तर्हि तन्मते तु एतावता परमदण्डिन औ इत्यत्र नुडागमः स्यादेव, परमदण्डिनौ इति स्यात्। तर्हि कथं तस्य निवृत्तिः तत्र उच्यते। अतः परमदण्डिनौ इत्यत्र ङमुडुवारणाय उञ्च पदे इत्यतः पदे इत्यनुवर्त्य, उञ्च पदे इत्यस्मात् सूत्रात् पदे इत्यस्य अनुवर्तनं स्वीकर्तव्यम्। अजादेः पदस्य ङमुडिति व्याख्येयम् इति शब्देन्दुशेखरे प्रपञ्चितं। नाम अजादेः पदस्य एव ङमुट्, सः अजादिः यः वर्तते परतः तस्य पदत्वं स्यात्। यतः उपरि त्रिष्वपि उदाहरणेषु पश्यन्तु, प्रत्यङ् आत्मा एकं पदं वर्तते, अतः तस्य कीदृशम् अजादिः पदं, तस्य आरम्भे आ इति अच् अस्ति। एवमेव सुगण ईशः, तत्र ईश इति एकं पदं वर्तते, तस्य आदौ अच् वर्तते, अतः सः अजादिः वर्तते। एवमेव सन्नच्युतः, अच्युतः, अच्युत् इति एकं पदं वर्तते, तस्य आरम्भे अच् अस्ति। परमदण्डिन औ इत्यवस्थायाम् औ इति तु पदं नास्ति, अतः सूत्रस्य एतादृशः अर्थः कर्तव्यः। किं मूल्यसूत्रार्थः कथं दृश्यते? ह्रस्वात् परः यः ङम् तदन्तं यत्पदं तस्मात् परस्य अचः नित्यं ङमुडागमः स्यात्। अत्र एवं सूत्रार्थः कर्तव्यः, यत्पदं तस्मात् परस्य अजादेः पदस्य अचः नित्यं ङमुडागमः कर्तव्यः इति तदेव उक्तं। स च अर्थः कथं लप्स्यते? तत्र नागेशेन युक्तिः प्रदत्ता वर्तते। किं नाम उञ्च पदे इति यत्पूर्वम् इत्यतः पूर्वं यत् सूत्रं पठ्यते तस्मात् सूत्रात्
पदे इत्यस्य अनुवृत्तिः स्वीकर्तव्या। सम्यक्। ततः अजादेः पदस्य गमुट् भवति। एवं रीत्या व्याख्यानं कर्तव्यं। ततः परमदण्डिन औ इत्यत्र औ इति यद्वर्तते तत्तु अच्रूपं तु अस्ति, परन्तु पदं नास्ति। तस्य पदत्वं प्रत्ययमात्रस्य पदत्वं न भवति। अतः एवं रीत्या युक्त्या तत्र अस्माभिः परमदण्डिन औ इत्यादिषु अपदेषु परेषु अपि, केवलेषु प्रत्ययेषु परेषु अपि तत्र ङमुडागमः यः, ङमुड अर्थात् नुडागमः यः प्राप्तः भवति तस्य निवारणं कर्तव्यम् इति शब्देन्दुशेखरे प्रपञ्चितं। नाम नागेशभट्टेन स्वकीये शब्देन्दुशेखरः इति ग्रन्थे, लघुशब्देन्दुशेखरः अथवा बृहच्छब्देन्दुशेखरः इति ग्रन्थे तत् प्रपञ्चितं। नाम तस्य विवरणं तत्र कृतम्। एवञ्च परमदण्डिनौ इत्यत्र कथं तत्र नुडागमः वार्यते इति काचित् युक्तिः अत्र उक्ता। यद्यपि प्रकृते उञ्चपदे इत्यतः पदे इत्यस्य अनुवर्तनं स्वीकृत्य सूत्रे ईषत् तत्र अर्थकरणे परिवर्तनं विधाय तत्र ङमुट् वारयितुं शक्यते इति अयं विषयः तु भवद्भिः अवगतः स्यादेव इति अहं चिन्तयामि। इतः पूर्वं ये पूर्वपक्षाः उत्तरपदे चावदादिविधौ इति वा अपि च पदव्यवायेभिः इति माशकुम्भवापेन इत्यत्र निदर्शनं स्वीकृत्य पूर्वपक्षिणा यः स्वकीयः पक्षः स्थापितः, सः सर्वोऽपि पक्षः अस्माभिः सद्यः श्रुतः पूर्णतया अग्रिमेषु प्रकरणेषु अनुपदमेव एतेषां विचाराणामपि तत्र विस्तरेण स्पष्टता भविष्यति। सद्यः श्रुताः एते विचाराः इति कृत्वा कश्चन संस्कारः तु निश्चयेन एतेन निर्मितः जातः स्यात् इति अहं भावयामि। पूर्णतया अवगमनमपि अपेक्षिते समये भविष्यति। अपेक्षितं चेत् तत्र उत्तरपदे चावदादिविधौ इति अग्रे इण्डेक्स् मध्ये वार्तिकं दृष्ट्वा नाम अन्ते तत्र सूच्यां वार्तिकं दृष्ट्वा तत् पृष्ठं प्रति गत्वा तत्र लेखितुं शक्नुवन्ति भवन्तः पादटिप्पण्यां यत् मया उत्तरपदे चावदादिविधौ इति न्यायं पठित्वा तत्र नमो ह्रस्वादजिगमननित्यम् इति सूत्रस्थः परमदण्डिनौ इत्यत्र इति पदस्थः विचारः अवगन्तव्यः अस्ति। एवमेव पदव्यवायेपि इत्यत्रापि एकां पादटिप्पणीं गत्वा लेखितुं शक्नुवन्ति। एवं पौर्वापर्यसम्बन्धः स्थापनाय भवतां साहाय्यं तत्र किञ्चन प्राप्तं भविष्यति। भवतु नाम इति अलं विस्तरेण नमो ह्रस्वादजिगमननित्यम् इति सूत्रस्थः एतावान् विशेषः अस्माभिः अद्य पठितः। इदानीं वयम् अग्रिमं प्रकरणं प्रति प्रविशामः, अग्रिमं सूत्रं प्रति प्रविशामः। अष्टमाध्यायः अस्ति। तत्र तृतीयः पादः वर्तते। तत्र आरम्भात् सूत्राणि एवं वर्तन्ते। मतुवसोरुसम्बुद्धौ छन्दसि अत्रानुनासिकः पूर्वस्य तु वा आदोटिनित्यम् अनुनासिकात् परोऽनुस्वारः समस्वरी पुमः खय्यं परे नश्छव्यप्रशान् इति। ततश्च उभयथ्रक्षु, ततः दीर्घादटिसमानपादे, ततः नृन्पे, ततः एतद् स्तववान् पायौ, ततः कानां रेडिते इति। सम्यक्।
एतावन्ति कानिचन सूत्राणि कति कानां रेडिते इति यावत् 12 सूत्राणि एतानि सन्ति। एतत् ऋप्रकरणम् अस्ति। किं प्रकरणं? ऋप्रकरणम्। अर्थात् एतैः 12 सूत्रैः तत्र यत् कार्यं मुख्यं क्रियते तत् कार्यं ऋ इति आदेशः। समीचीनम्। अतः अस्य ऋप्रकरणस्य तत्र सूत्राणाम् अस्माभिः पाठः कृतः। अष्टाध्याय्याम् अस्माकं ज्ञानं भवतु यत् ऋप्रकरणं क्व भवति इति। यद्यपि तत्र अन्यदपि तत्र सूत्रं वर्तते, यथा ससजुषोरुः, तेनापि ऋत्वं क्रियते, परन्तु तद् अत्र नास्ति, तद् अन्यत्र पठिष्यते अस्माभिः। सद्यः ऋप्रकरणे विधायकानि इमानि 12 सूत्राणि अस्माभिः विशेषेण बुद्धौ स्थापनीयानि। अष्टमाध्यायस्य 3. पादस्य आरम्भः च अयं भवति। सम्यक्। मया किमर्थम् आदौ एव ऋप्रकरणं ज्ञापितं, सा स्पष्टता अचिरेण भविष्यति। अस्तु, तत्रैव पश्यामः 5मं सूत्रं भवति उपरिष्टात्। मतुवसौ ऋसम्बुद्धौ इत्यतः 5मं सूत्रं किं? समः सुटी इति इदानीं पठनीयं। तत्र समः इति षष्ठीविभक्तेः एकवचनं भवति। तर्हि मूलशब्दः कः इति चेत् सम् इति मूलशब्दः भवति। सम्यक्। सुटी इति सुट् इत्यस्य तत्र सप्तमी विभक्तेः एकवचनं भवति। सम्यक्। कथयति तत्र व्याख्याता सम इति षष्ठ्यन्तम्। अस्तु, सम्यक्। मतुवसो ऋसम्बुद्धौ इत्यतः सूत्रमस्ति खलु, प्रथममेव सूत्रमस्मिन् पादे। मतुवसो ऋसम्बुद्धौ छन्दसि इति सूत्रं। तस्मात् कथयति इत्यतः ऋग्रहणम् अनुवर्तते, नाम ऋ इति अनुवर्तते इत्यर्थः। तर्हि अनुवृत्तिः गृहीता। इदानीं सूत्रार्थः कर्तव्यः। तदाह समो रुः स्यात् सुटी इति। सुट् कः अस्ति तत्तु ज्ञास्यते। नाम सम् इत्यस्य ऋ इति आदेशः भवति कदा? यदा सुट् परतः भवति। अयं सुट् कश्चन आगमः वर्तते, केन विधीयते? अचिरेण ज्ञास्यते। आम्, अत्र इदमपि एकं कथयितुम् इच्छामि। इदानीं वयम् अग्रे विशिष्टः प्रयोगः साधनीयः अस्ति अस्माभिः, संस्कर्ता इति। एवं खलु? तत्रापि 800 रूपाणि साधनीयानि सन्ति। पश्यन्तु, एकस्यैव संस्कर्ता इत्यस्य विकल्पैः उपविकल्पैः 800 रूपाणि, 108 इति एतावन्ति रूपाणि अस्माभिः अग्रे साधयिष्यन्ते। सम्यक्। तर्हि तेषाम् 800 रूपाणां सिद्धेः यात्रा अधुना आरब्धा भवति। अतः सा यात्रा इदानीं कर्तव्या। तस्याः यात्रायाः प्रथमम् इदं सोपानं किं? समः सुटी। सम्यक्। तर्हि ऋप्रकरणं ज्ञातं, किं च वयम् इदानीं साधयितुम् आरब्धवन्तः स्मः इत्यपि ज्ञातम्। अग्रे अनुसरामः। किं कथयति व्याख्याता? ऋ इत्युकारः इत्, नाम ऋ इत्यस्मिन् यः उकारः अस्ति सः अनुनासिकः। एवं खलु? अतः एव उपदेशे जनुनासिक इत् इत्यनेन तस्य इत् संज्ञा करिष्यते। तदनन्तरं तस्य लोपः इत्यनेन तस्य लोपः भविष्यति। एवं खलु? तस्य अवशेषः तु कः? ऋ इत्येव, नाम उकारः तत्र इत् संज्ञकः अस्ति इत्यर्थः। समीचीनम्। अग्रे कथयति
अलोन्त्यस्येति मूले उक्तवान् खलु अलोन्त्यस्य तत्र कथयति व्याख्याता उपतिष्ठते इति शेषः इति नाम अलोन्त्यस्य इति परिभाषा अत्र उपतिष्ठते अर्थात् उपस्थिता भवति कुतः षष्ठीश्रवणेन षष्ठी क्व श्रूयते समः इत्यत्र श्रूयते अतः तदेव षष्ठीनिर्दिष्टस्य अन्त्यस्याल आदेशो भवति इति अस्माभिः पूर्वं परिभाषाप्रकरणे अथवा तत्तत्प्रकरणे बहुधा अलोन्त्यस्य इत्यस्य प्रयोगः दृष्टः अग्रे चापि प्रायः ग्रन्थान्तं पश्यन्तः एव भविष्यामः। अस्तु अग्रे कथयति सम्पूर्वात् करोतेः त्रिचि अर्थात सम उपसर्गपूर्वकात् करोतेः अर्थात षष्ठी विभक्तेः एकवचनमस्ति करोतेः अर्थात कृ इति धातोः नैव षष्ठी नास्ति पंचमी अस्ति करोतेः अर्थात कृ इति यः धातुः डुक्रियकरणे तस्मात् ष्टिपानिर्देशः कृतः अस्ति अत्र यथा एति एधति ऊट्सु एतेधत्यूट्सु इति खलु पठितं तत्र एति एधति इति द्वयोः धातोः ष्टिपप्रत्यययोजनेन निर्देशः कृतः अस्ति तद्वत् अत्रापि व्याख्यात्रा अपि कृधातोः ष्टिपानिर्देशः कृतः अस्ति कृधातोः ष्टिपप्रत्ययः यदि योजितः भवति तस्य ति इति अवशिष्यते करोति इति शब्दरूपम् अर्थात् प्रातिपदिकं सिद्धं भवति कुतः यतः सः ष्टिप् कृत् प्रत्ययः अस्ति धातूनां निर्देशार्थम् एव सः ष्टिप् उपयुज्यते केन इक्ष्टिपौ धातुनिर्देशे सम्यक् अस्तु तर्हि उच्यते सम्पूर्वात् करोते स्त्रिचि नाम सम् उपसर्गपूर्वकात् डुक्रुञ्यकरणे इति धातोः त्रिच् प्रत्ययः केन णुल् त्रिचौ इति सूत्रमग्रे पठिष्यते का स्थितिः सम् तृ इति स्थितिः सम्यक् तदनन्तरम् एकं सूत्रम् अस्माभिः अग्रे पठिष्यते सम्परिभ्यां करोतौ भूषणे सम्यक् नाम सं परि इति आभ्यां परतः कृ इति धातुः यदि भवति तर्हि तस्य कृ इति धातोः सुट् इति आगमः भवति इति तेन उच्यते अतः कथयति अग्रे व्याख्याता इति सुडागमे नाम कृ धातोः सुडागमः क्रियते सुट् टित् अस्ति टित्वात् यस्य उक्तः प्रकृते कस्य उक्तः कृ धातोः उक्तः सम्यक् तस्य आद्यवयवः भवति नाम प्रथमः अवयवः भवति अतः कृ इत्यस्मात् पूर्वम् आगत्य स् इति तिष्ठति का स्थितिः जायते सं स् कृ तृ अर्थात सं सकृ तृ कृ धातोः त्रिचि किं रूपं भवति कर्ता तत्र विभक्तिकार्याणि यानि सन्ति तानि अस्माभिः तत्र शब्दाधिकारप्रकरणे पठिष्यन्ते सम्यक् तर्हि प्रकृते कर्ता इति भवति तस्य कर्ता इत्यत्र कृ धातुः अस्ति तस्य सुडागमः अतः संस्कर्ता इति स्थिते सम्यक् मस्य ऋत्वं सम्यक् संस्कर्ता इत्यवस्थायां समः सुटि इत्यस्मै सूत्राय यद्यदपेक्षितं तत्तत् सर्वं लभ्यते वा न वा सम् इत्यत्र सम् इति वर्तते तस्मात् परतः सुट् अपि वर्तते अतः समः सुटि इत्यनेन अस्य नाम सम् इत्यस्य मकारस्य सुटि परतः ऋत्वं विधीयते अतः का स्थितिः जायते तत् कथयति अग्रे सर् स्कर्त्येति स्थिते नाम ऋत्वविधानं तत्र ऋत्वे अस्माकं उकारस्य इतसंज्ञा भवति खलु अतः र अवशिष्यते नाम एषः र यः अवशिष्टः सः रु एव तस्य अनुबन्धस्य लोपः जातः अस्ति तावदेव अतः सर् स्कर्ता इति जातं तर्हि मित्राणि
एषः आरम्भः अस्ति संस्कर्ता इत्यस्य 800 रूपाणां यात्रायाः तत्र प्रथमे सोपाने अस्माभिः सद्यः केवलं मकारस्य ऋत्वं कृतं वर्तते स्कर्ता इति स्थितिः प्राप्ता वर्तते। इतः अग्रिमा स्थितिः तु अस्माभिः अग्रिमेषु सूत्रेषु पठिष्यते। अतः अग्रिमाणां सूत्राणाम् अत्र या प्रवृत्तिः अस्ति तां प्रवृत्तिं वयम् अग्रिमेषु पाठेषु ज्ञास्यामः। अद्यतनः पाठः तावत् अत्रैव उपसंह्रियते। अत्रैव मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। एवञ्च तत्र हल्सन्धिप्रकरणस्यास्य 14 पाठः सम्पन्नतां गतः।